ओम प्रार्थ्य देवदेव जगन्नाथ जगद आनंदकारण महन्यास पाठ पूर्वकं जपकर्मणि प्रवृत्तोऽहं अनुज्ञां देहि मे प्रभो। ओम नमो भगवते रुद्राय। ओम अथाद पंचांग रुद्राणां न्यासविधिं व्याख्यास्यामः। ओंकार मंत्र संयुक्तं नित्यं ध्यायन्ति योगिनः। कामदं मोक्षदं तस्मै नकाराय नमो नमः। ओम भूर्भुवः स्वः। ओम नमस्ते रुद्रमण्यवहुतो दैषवे नमः। नमस्ते अस्तुधन्वने बाहुभ्यामुदते नमः। ओम गंघं गंघं नम। ओम नमो भगवते रुद्राय। नमो पूर्वांगरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ओम भूर्भुवः स्वः। ओम निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वराय नमः। ज्वरलिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्य स्थापयति पाणिमन्त्रं पवित्रम्। ओम शरण्यं। ओम नमो भगवते रुद्राय। ओम दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ओम भूर्भुवः स्वः। ओम शिं अभयमृत्युरमृतं नागं वैवस्वतो नो अभयं कृणोत। पर्णं वनस्पतिर्वाभिनश्यीयतागुं रजस्सततां नश्च धीमतिः। ओम घण्टं ओम नमो भगवते रुद्राय। शिव ओम पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभोजस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ओम भूर्भुवः स्वः। ओम वां प्राणानां ग्रन्थिरसिरुद्रोमाभिषान्तकः तेनान्येनाप्यायस्व। ओम धं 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 धन्नं। ओम नमो भगवते रुद्राय। वां ओम रुद्राङ्गरुद्राय नमः। यत्र रुद्रस्थितं देवं सर्वव्यापिनमीश्वरं यौलिङ्गं बोधये नित्यं जकाराय नमो नमः। ओम भूर्भुवः स्वः। ओम यं यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो नमः। ओम बं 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 बं। ओम नमो भगवते रुद्राय। यं ओम ऊर्ध्वाङ्गरुद्राय नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पर्धितेजोरगं गम्भीरध्वनिविश्रुतोत्रम् अर्धेन्दुर्विलोलपिङ्गलजटाभारप्रबोधोदकं वन्दे सिद्धसुरासुरेन्द्रनमिदं पूर्वं मुखं शूलिनः। ओम कण्ठं गन्धं। ओम नमो भगवते रुद्राय। ओम पूर्वमुखाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरकरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभ्रमराञ्जनद्युतिनिभं यावृत्तलिङ्गे क्षणं कर्णोद्भासितभूमिमस्तकमणिं प्रोद्भिन्नगं
सर्वाङ्कुरम् सर्वप्रोतकपालशक्तिसकलव्याकीर्णसञ्चारकम् वन्दे दक्षिणमीश्वरस्य कुटिलम् भूतमुद्रम् मुखम् ॐ ह्रीं चञ्चञ्चञ्चन्यम् ईं ॐ नमो भगवते रुद्राय ॐ मं दक्षिणमुखाय नमः सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाजु भवे भवस्वमान् भवोद्भवाय नमः आहेयाचलचन्द्रकुन्दधवनम् भोक्षीरवेण प्रभम् भस्माभृक्तमनङ्गदेहदहनज्वालावलीलोचनम् ब्रह्मेन्द्रादिमरुद्गणैस्तुतिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखम् पश्चिमम् ॐ ॐ ठन् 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 ठन्नम् ॐ नमो भगवते रुद्राय ॐ शिं पश्चिममुखाय नमः वामदेवाय नमो श्रेष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबलाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुममण्डितं सुतिलकं व्यापाण्डमण्डस्थलम् रोभिक्षेपकटाक्षवीक्षणरसत्संसक्तकर्णोत्फलम् स्निग्धम् बिम्बफलाधरम् प्रहसितम् लीलालकालङ्कृतम् वन्दे पूर्णशशाङ्कमण्डलनिभम् वक्त्रम् हरस्योत्तरम् ॐ ऐं तन्नम् ऐं ॐ नमो भगवते रुद्राय ॐ वाम् उत्तरमुखाय नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवम् व्यक्ताव्यक्तगुणेतरम् सुवर्णम् षट्त्रिंशदत्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति सदा योगिभिः वन्दे तामसवर्जितम् तृणेनम् सूक्ष्मातिसूक्ष्मात् परम् शान्तम् पञ्चममीश्वरस्य वदनम् कव्याभितेजोमयम् ॐ नमो भगवते रुद्राय ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिपादो दक्षिणे पादु शङ्करः पश्चिमे पादु विश्वेशो नीलकण्ठस्तोत्तरे ऐशान्यां पादु मां सर्वो ग्रामीण्यां पार्वतीपतिः नैऋत्यां पादु मां रुद्रो वायव्यां नीललोहितः ऊर्ध्वे त्रिलोचनः पादु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यो सर्वतः पादु शङ्करः यावे रुद्रशिवा धनोरघोरापापकाशिनी प्रयाणस्तनुभाषन्तमया गिरिशन्ताभिजागशीः शिखायै नमः अस्मिन् महत्यर्णवेन्द्रयज्ञे भवामहि एषागुं सहस्रयोजने वधन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्राधिभूम्याः एषागुं सहस्रयोजने वधन्वानि तन्मसि ललाटाय नमः हं संश्रुतिषत्वसुरन्तरिक्षसद्धोतावेदिषदतिर्दुरोणसत् बृहद्वरसदुदसत्योमसदब्जा गोजारधजा अद्रिजारतं बृहत् भ्रुवोर्मध्याय नमः प्रणमनय्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताय नमः नमः सुत्राय च बद्धाय च नमः काट्याय च नीत्याय च कर्णाभ्यां नमः मानस्तोके तनये मान आयुष्मानो गौषमानो अश्वेषुरीर्षः वीरान्मानो रुद्रभावितो वधीर्हविष्मन्तो नमसा विदेवते कासिकायै नमः अपगत्यधनुस्वगं सहस्राक्षसतेषु ते निशीर्यशल्यानां मुखा शिवो नः सुमना भव मुखाय नमः नीलग्रीवाशिनिगण्ठाः सर्वा अधक्षमाचलाः येषां सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवाशिनिगण्ठाधिपतिं रुद्रा उपश्रिताः येषां सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्मायुधायानाथाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः याते हेतरमे लक्ष्महस्ते भवोवते नमः बाहुभ्यां नमः दीर्घानि प्रचरन्ति सदावन्तो निषङ्गिनः येषां सहस्रयोजने वधन्वानि तन्मसि अस्माभ्यां नमः प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्वमा भवोद्भवाय नमः मङ्गलाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबलनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः
नमः हिरण्यवाहयस्य दुशान्तपदये नमः नमः रथवर्तिनो विशल्यो बाणवागं मुदा मणिषण्णस्य शवाभुरस्य विषङ्गतिः नमः हिरण्यगर्भस्तमवर्तकाग्रे भूतस्य जातः पतिरेकः आसीत् कस्मै देवाय हविषा विधेम शिवो न स्वमना भव वृक्षायुधं निधाय कृत्रिं वसान आचरविनाकं विप्रदागहे नामधिपतयो विशिखासक्तवर्तिनः सहस्रयोजने वधन्वानि तन्मसे नमः विविध्यन्ति मात्रेषु विपतो जनाने सहस्रयोजने वधन्वानि तन्मसे शिराजातवेदाः परमं बलं पुंशिरमुत्तमं जातवेदश्रीमाता ब्रह्मभूर्भुवस्सु वरो नमः मानवमानो अर्भकं मानवोक्षन्तमुदमानभोक्षितं मातरं प्रियामानस्तमोरुद्रवीर्षवो स्वरेणापसेन पदमोदपतो दीर्घपदधनमाविनाकः नमः बाहु सभ्यो प्रतिहिताभिवस्तास्पदे परिदीयाथेन रक्षो आमित्रागम् अपवादमानः नमः भवनं चित्रं बहुधा जातं जायमानं जयते रुद्रस्तस्मै रुद्राय नमो अस्तु सहस्रयोजने वधन्वानि तन्मसे ग्रीवाय सहस्राक्षाय मीदुषे नेत्राय नमः धर्मनस्तो सहस्रयोजने वधन्वानि तन्मसे भक्ताय नमः नमो भगवते रुद्राय नमः नासिकाय नमः ललाटाय नमः मुखाय नमः भुजगाय नमः दक्षिणहस्ताय नमः वामहस्ताय नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भव स्वां भवाय नमः देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अनस्तु विप्लरूपेभ्यः रुद्राय नमः विद्महे महादेवाय धीमहि नमो रुद्र प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा शिवो मे अस्तु सदा शिवो नमः श्रीहंस गायत्री स्तोत्र महामन्त्रस्य परमात्मा देवता गायत्री बीजं शक्तिः लोकीलकं गायत्री जपेति सर्वमञ्चाभ्यां नमः मध्यमाभ्यां नमः सर्वविषयाभ्यां नमः हृदयाय नमः स्वाहा शिखायै वषट् हंसोत्रयाय वौषट् सहस्राय स्वरोमिति दिग्बन्धः चित्रोपदीपं दिविरापहारं पश्यामिते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं देवालय प्रोक्तो जीवो देवः सनातनः ज्ञाननिर्माल्यं सोऽहं भावेन बोधये सोऽहं हंसः हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंसेति यो गुरुनाथ हंसो नाम सदाशिवः एवं ज्ञानविधिकृत्वा
संपूर्णमारभे भूर्भुवस्सुवरो ॐ नं नारायणमिन्द्रमविदारमिन्द्रगं हवे हवे सुसुतगं शोरमिन्द्रम् कुबेरशक्रं दुरहोदमिन्द्रस्य स्वस्ति नो भगवानामिन्द्रः पूर्वदिग्भागे इन्द्राय वज्रहस्ताय देवाधिपतये ऐरावतवाहनाय साङ्गाय सायुधाय सशक्तये सपरिवाराय सर्वालङ्कारभूषिताय उमामहेश्वरवार्षदाय नमः इन्द्राय नमः पूर्वदिग्भागे स्थाने इन्द्रस्वप्रेतो भगवतो मकरजो भवतो भूर्भुवस्सुवरो वर्णो अग्ने वरुणस्य विद्वान् देवस्य हेतोमयासि श्रेष्ठाः गजरितो वन्दितमश्वशुजानो विश्वाद्वेषाकं सिंप्रमभ्यस्मते आग्नेयदिग्भागे आग्नेये शक्तिहस्ताय देवोऽधिपतये समाहनाय शान्ताय सायुधाय शक्तये सपरिवाराय सर्वालङ्कारभूषिताय उमामहेश्वरवार्षदाय नमः आग्नेये नमः आग्नेयदिग्भागे नेत्रस्थाने अग्निस्वप्रेतो सुप्रसन्नो वरदो भवतो भूर्भुवस्सुवरो ब्रह्मं सुवर्णः पन्थामभयं कृणोतु नक्षत्रे यमये राजाः देवाचित्रकं हविषाय जामादिग्भागे यमाय दण्डहस्ताय धर्माधिपतये महिषवाहनाय साङ्गाय सायुधाय सशक्तये सपरिवाराय सर्वालङ्कारभूषिताय उमामहेश्वरवार्षदाय नमः यमाय नमः दक्षिणदिग्भागे कर्णस्थाने यमः सुप्रेतो वरदो भूर्भुवस्सुवरो तस्करस्यान्वेषे दिग्भागे निवृतये खड्गहस्ताय रक्षोऽधिपतये परमाहनाय साङ्गाय सायुधाय सशक्तये सपरिवाराय सर्वालङ्कारभूषिताय उमामहेश्वरवार्षदाय नमः सुप्रीतौ सुप्रसन्नो वरदो भवतो भूर्भुवस्सुवरो ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः हेरमाणो वरुणेह बोद्धिर्षगं समान आयुप्रमोषे पश्चिमदिग्भागे वरुणाय पाशहस्ताय जलाधिपतये मकरवाहनाय साङ्गाय सायुधाय सशक्तये सपरिवाराय सर्वालङ्कारभूषिताय उमामहेश्वरवार्षदाय नमः दिग्भागे बाहुस्थाने वरुणः सुप्रीतः प्रसन्नो वरदो भवतो भूर्भुवस्सुवरो आनो नियद्भिश्शतनीभिरध्वराभिरुपयाभियज्ञायो हविषिमादयस्व स्वस्तिभिः सदा नः दिग्भागे भायवे साङ्कुशध्वजहस्ताय प्राणाधिपतये प्रवाहनाय साङ्गाय सायुधाय सशक्तये सपरिवाराय सर्वालङ्कारभूषिताय उमामहेश्वरवार्षदाय नमः वायुव्यदिग्भागे नासिकास्थाने वायुसुप्रीतः प्रसन्नो वरदो भवतो भूर्भुवस्सुवरो मेरुं सोमप्रदेतवान्तो अशीमहि सम्मुत्तरदिग्भागे सोमाय हृदकलशहस्ताय नक्षत्राधिपतये अश्ववाहनाय साङ्गाय सायुधाय सशक्तये सपरिवाराय सर्वालङ्कारभूषिताय उमामहेश्वरवार्षदाय नमः सोमाय नमः उत्तरदिग्भागे हृदयस्थाने सोमः सुप्रीतः सुप्रसन्नो वरदो भवतो भूर्भुवस्सुवरो शान्तमीशानन्दगतस्तस्तु षस्पतिं वीरन्तिं ममते भूमहे भयं ओषानो यथा वेदसत्कृते क्षिरावायुरब्धस्वस्तये ईशान्यदिग्भागे ईशानाय त्रिशूलहस्ताय भूताधिपतये वृषभवाहनाय साङ्गाय सायुधाय सशक्तये सपरिवाराय सर्वालङ्कारभूषिताय उमामहेश्वरवार्षदाय नमः ईशानाय नमः ईशान्यदिग्भागे नाभिस्थाने ईशानः सुप्रीतो सुप्रसन्नो वरदो भवतो भूर्भुवस्सुवरो अस्मे रुद्रामेघनापर्वतासो केवलभूतौ सदोषाः यशंसते सुमते धायि तत्र इन्द्रज्येष्ठा अस्माकं तु देवाः ओद्वदिग्भागे ब्रह्मणे पद्महस्ताय प्रजाधिपतये हंसवाहनाय साङ्गाय सायुधाय सशक्तये सपरिवाराय सर्वालङ्कारभूषिताय उमामहेश्वरवार्षदाय नमः पूर्वदिग्भागे मूर्धस्थाने ब्रह्मा सुप्रीतः सुप्रसन्नो वरदो भवतो
विष्णवे नमः अधोदिग्भागे पादस्थाने विष्णु सुप्रेम शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च रवीन्द्र रवीन्द्र गुंहवे हवे सुरं शोरमिन्द्रं भुवेन शक्रं गुरुहो रवीन्द्रः स्वस्तिनो भगवान् शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय नमो भूर्भुवस्सुवः रुद्राय नमः ओम भूर्भुवस्सुवः नाम राम नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च अग्ने वरुणस्य विद्वान् देवस्य हेणोपयासि चेताः यदिष्टोमन्वितमशोषुजानो विश्वाद्वेषातुं सिप्रभवग्रस्मते शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय भागे नेत्रस्थाने रुद्राय नमः ओम नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च गणपन्थामभयं कृणोतो यस्मिन् नक्षत्रे यमयेति राजा अस्मिन् मध्यजति चरतदेवाः सहस्रकं भविषाय जामः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय भूर्भुवस्सुवः कर्णस्थाने रुद्राय नमः भूर्भुवस्सुवः नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च सन्मन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्ते विद्या नमो देवी गुरुदेवभ्यमस्तु मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय भूर्भुवस्सुवः भागे रुद्राय नमः भूर्भुवस्सुवः नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः समान आयु प्रमोषे भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय मङ्गलं भूर्भुवस्सुवः सप्तदिग्भागे वायुस्थाने रुद्राय नमः भूर्भुवस्सुवः नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च शतिभिरद्भरं सहस्रिभिरुपयाहि यज्ञम् आयो अस्मिन् अभिमानयस्व शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ब्रह्मं भूर्भुवस्सुवः वायुर्दिग्भागे नासिकास्थाने रुद्राय नमः भूर्भुवस्सुवः नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च देवी सुभगा सपत्नी शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय सन्ते भूर्भुवस्सुवः दिग्भागे हृदयस्थाने रुद्राय नमः भूर्भुवस्सुवः नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय शंभ्रं भूर्भुवस्सुवः ईशान्यदिग्भागे नाभिस्थाने रुद्राय नमः भूर्भुवस्सुवः नमः शंभवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेह नापर्वतासो रुद्रात्ते बलभूतो सलोषाः शंसरे सुरदेवायि वज्र इन्द्रद्येथा अस्मान् अवन्तु देवाः शंभवे च मयोभवे च नमः
नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ह्रां ह्रां भूर्भुवस्सुवरोर्धरिग्भागे मूर्धस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च निदेशनी यच्छामि सर्व संप्रदाः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय नाम्यां भूर्भुवस्सुवरोर्दिग्भागे पादयोः स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च भूरसिद्धवाहनौरौद्रेणानीकेन पाहिमाग्ने मामामाहिंसे शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरोर्दिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नीकेन बाधिमाग्ने मामामाहिंसे शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरोर्दिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नीकेन पाहिमाग्ने मामामाहिंसे भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरोर्दिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नीकेन पाहिमाग्ने मामामाहिंसे शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरोर्दिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नीकेन पाहिमाग्ने मामामाहिंसे शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरोर्दिग्भागे रुद्राय नमः भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नीकेन पाहिमाग्ने मामामाहिंसे शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरोर्दिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नीकेन पाहिमाग्ने मामामाहिंसे शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरोर्दिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नीकेन पाहिमाग्ने मामामाहिंसे शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरोर्दिग्भागे रुद्राय नमः ॐ भूर्भुवस्सुवः नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नीकेन पाहिमाग्ने
ब्रह्मामाहिगुंसे शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च नमो भगवते रुद्राय नमो भूर्भुवस्सुवरो स्थाने रुद्राय नमः भूर्भुवस्सुवः ॐ नमः शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च केन पाहि माग्ने ब्रह्मामाहिगुंसे शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च नमो भगवते रुद्राय नमो भूर्भुवस्सुवरो स्थाने रुद्राय नमः भूर्भुवस्सुवः ॐ नमः शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च वासिनमस्वान् रुद्रेणानीकेन पाहि माग्ने ब्रह्मामाहिगुंसे शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो स्थाने रुद्राय नमः भूर्भुवस्सुवः ॐ ऐं नमः शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च रुद्रेणानीकेन पाहि माग्ने ब्रह्मामाहिगुंसे शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च नमो भगवते रुद्राय ऐं भूर्भुवस्सुवरो स्थाने रुद्राय नमः भूर्भुवस्सुवः ॐ नमः शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च रुद्रेणानीकेन पाहि माग्ने ब्रह्मामाहिगुंसे शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो स्थाने रुद्राय नमः भूर्भुवस्सुवः ॐ नमः शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च रुद्रेणानीकेन पाहि माग्ने ब्रह्मामाहिगुंसे शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो स्थाने रुद्राय नमः भूर्भुवस्सुवः नमः शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च रुद्रेणानीकेन पाहि माग्ने ब्रह्मामाहिगुंसे शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो स्थाने रुद्राय नमः भूर्भुवस्सुवः नमः शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च रुद्रेणानीकेन पाहि माग्ने ब्रह्मामाहिगुंसे शम्भवे तमयो भवेद नमः शङ्कराय तमयस्कराय नमः शिवाय शिवतराय च नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो स्थाने रुद्राय नमः सर्वभावाय प्रवच्छते सर्वभूतेषु भवते भूतप्रेतपिशाच ब्रह्मराक्षसयक्षयमदूत शाकिनी नागिनी सर्वश्वापदवृश्चिकतस्कराद्रुपगादाः सर्वे ज्वलन्तं पश्यन्तो मां सकुटुम्बं रक्षन्तु सर्वेषु लोकेषु स्थित नर मृग पशु पक्षी स्थावर जंगमादीनान् रक्षन्तु मनो ज्योतिर्जुषदामाज्यं गच्छन्न यज्ञगं समिमं दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवाधिमालयन्ताय नमः समिधाजनानां प्रतिभेदमिवाजते मुरासामायं प्रभयामुज्जिहाना प्रमाणवस्य स्रवेणाकमच्च नमः पृथिव्या अयं सिद्धिं वदे नमः
ఈశ్వరనమృతాయ కాదమగ్నిం కవిదిం సముద్రాజమతిభిం జనానామాసన్నమాత్రం జగయంత దేవాని దేవర్మభిచ్ఛాదయామి సోమస్వారాజామృతేనాభివస్తాం పూర్వణీయో వరివస్తే అస్తు జయంతం త్వామనుమదంతు దేవాయ దివా పాపకోసి వైద్యుదోసి ప్రజాభ్యో యజమానాయ లోకం పట్యంత తప్యామృత్వాసే మన్మదసృజత తదామయమాత్మనా మధ్యేయేతి ఆత్మన్నాత్మన్నిత్యామంత్రయత తస్మై దశమతం హోత ప్రత్యశృణోత్ దశభూతో భవతే హోతో హవైనామైషః ఏతం దశహోతం సంతం దశహోతేత్యాచక్షతే పరోక్షేణ ప్రియాని వహి దేవాః అన్నాత్మన్నిత్యామంత్రయత సమతం భూత ప్రత్యశృణోత్ హోతో భవతే హోతో హవైనామైషః ఏతం సప్తహోతం సంతం దశహోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియా ఇవ హి దేవాః అన్నాత్మన్నిత్యామంత్రయత తస్మై షష్టమం హోత ప్రత్యశృణోత్ భూతో భవతే హోతో హవైనామైషః ఏతం షడ్భూతం సంతం షడ్భూతేత్యాచక్షతే పరోక్షేణ ప్రియాయ వహి దేవాః అన్నాత్మన్నిత్యామంత్రయత పంచమం హోత ప్రత్యశృణోత్ హోతో భవతే హోతో హవైనామైషః ఏతం పంచభూతం సంతం హోతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియా ఇవ హి దేవాః అన్నాత్మన్నిత్యామంత్రయత తస్మై షష్టమం హోత ప్రత్యశృణోత్ చతుర్భూతో భవతే చతుర్భూతో హవైనామైషః ఏతం చతుర్భూతం సంతం చతుర్భూతేత్యాచక్షతే పరోక్షేణ పరోక్షప్రియా ఇవ హి దేవాః బ్రవీత్ విఠలం హోత ప్రత్యశ్రౌహి వయైనానాఖ్యాతారయితే చతుర్హోతారయిత్యాచక్షతే బ్రహ్మణో భవతి ఏవం వేదాత్మనే నమః ఏతం భూతం భువనం భవిష్యత్ పరిగృహీతమృతేన సర్వం येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिव संकल्पमस्तु कर्माणि प्रचलन्ति धीरायतो वाचा मनसा चारुयन्ति कर्माण्यपसो मनीषिणो यज्ञे गृह्णन्ति विदते रुधिरापूर्वं यज्ञमन्तं प्रजानां तन्मे मनः शिव संकल्पमस्तु ज्ञानमुदये ज्योतिरन्तर्वृतं प्रजासो यस्मान्नर्ते किञ्चन कर्म क्रियते तन्मे मनः शिव संकल्पमस्तु अभिरश्वानि वयं मनुष्याणि नीयते भेषजत्वादिनैव तन्मे मनः शिव संकल्पमस्तु सामयजोगं श्रेयस्मिन् प्रतिष्ठारचनादिवाराः प्रजानां तन्मे मनः शिव संकल्पमस्तु त्रिशतकं सुवीरं यज्ञस्य गुह्यं नवनाभमाय्यं तन्मे मनः शिव संकल्पमस्तु यज्ञाग्रतो दूरमुदयितु सर्वं तदुरुक्तस्य तथैवैति ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु एतं विश्वं जगतो बभूव ये देवा विमहतो जातवेदाः तन्मे मनः शिव संकल्पमस्तु नद्यो पृथिवीजान्तरिक्षं च ये पर्वता प्रतिशोधितश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिव संकल्पमस्तु मनोहृदयं ये च देवाये दिव्या आपो ये सूर्यरश्मिः ये श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनः शिव संकल्पमस्तु चिन्त्यं च प्रमेयं च व्यक्ताव्यक्तमहं च सूक्ष्मवरज्ञेयं तन्मे मनः शिव संकल्पमस्तु एकादशशतं च सहस्रं चायुतं च तन्मे
शिवसङ्कल्पमस्तु यस्यैनं धीराः पुनन्ति कवयो ब्रह्माण्डमेतद्वा वृणदगिन्दम् जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परतरं ब्रह्मणः परतो हरिः यत्परात् परतो धीरं तन्मे मनः शिवसङ्कल्पमस्तु परतरं दैव तत्परात् चैव यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु वेदादिषु गायत्री सर्वव्यापी महेश्वरी सामाधर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु देवं महादेवं प्रयतः प्रणतः शुचिः सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु सर्वेषु वेदेषु पठ्यते जगदीश्वरः कालो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु ध्यायुषा च बलेन च प्रजया मनुष्यपुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु यजामहे सुगन्धिं पुष्टिवर्धनं वन्दनां मृत्योर्मुक्षीयमामृता तन्मे मनः शिवसङ्कल्पमस्तु शिखरे रम्ये शङ्करस्य शिवालये तत्र मोदन्ति तन्मे मनः शिवसङ्कल्पमस्तु वासं हिमवद्गिरिसंस्थितं तन्मे मनः शिवसङ्कल्पमस्तु चक्षुरुत विश्वतो मुखो विश्वतो हस्तौ विश्वतस्मात् सम्पदत्रयज्ञामार्थिति जनयन् देवये कस्तन्मे मनः शिवसङ्कल्पमस्तु वेदानधीयेन सर्वशास्त्रमयं विदुः इतिहासपुराणानि तन्मे मनः शिवसङ्कल्पमस्तु रुद्रवीरशस्तन्मे मनः शिवसङ्कल्पमस्तु लोकेतनये मान आयुषिमानो गोषिमानो अस्वेजुवीर्यः वीरान्मानो रुद्रवामितो बले हविष्मन्तो नमसा विषेमते तन्मे मनः शिवसङ्कल्पमस्तु सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ओद्धरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु रुद्राय प्रदेतसे मे दुष्टमाय लभ्यसे वसन्तमधुं हृदये रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ज्ञानं प्रथमं पुरस्तात् द्वितीयमतः सुरजो वेन आपः प्रिया उपमा अस्य विष्टा सदश्च योनिमसदश्च विभस्तन्मे मनः शिवसङ्कल्पमस्तु प्राणतो निमिषतो महित्वैकयित्रा जगतो बभूव अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु बलदायस्य विश्व उपासते त्रिशैलस्य देवाः यस्य छायाद्रयस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु रुद्रो अग्नव्यो अप्सयो षडीरियो रुद्रो विश्वाभुवना विवेद तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ईश्वरीकं सर्वभूतानां तामिहोपक्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु चैव जयद्विदुः महादेवं च तत्त्वयं तन्मे मनः शिवसङ्कल्पमस्तु शिवसङ्कल्पकं सदा ध्यायन्ते ब्राह्मणाः मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु नमो भगवते रुद्राय शिवसङ्कल्पकं हृदयाय नमः
देवायज्ञं तन्वानाः अवद्धन् पुरुषं पशुं नैयज्ञं बर्हिषद्भौक्षन् पुरुषं जातमग्रतः तेन देवाय यन्द साध्याविषयश्चये तस्मात् यज्ञात् सर्वहुतः समृतमक्षतभाज्यं पशोविस्तायश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्रये तस्मात् यज्ञात् सर्वहुतः यज्ञे छन्दागं यज्ञे तस्मात् यजुस्तस्मादजायत तस्मादश्वादजायन्त यज्ञे चोभयादतः रावो हयज्ञे तस्मात् जातादजावयः यत्पुरुषं जलदो कलिराव्य कल्पयन् अभङ्गिमस्य गौ बाहो काभोरुर्वादामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ओरोदस्य यद्वैश्यः तद्भागं शूद्रो अजायत चन्द्रमामनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रस्याग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्षोद्यौ समवर्तत अभ्यां भूमिर्दिशश्रोत्रात् ततः लोकागुं कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु काले सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदग्रदास्ते राधा पुरस्ताद्यमुदाजहार शक्यप्रविद्वान् प्रतिदशरस्रः तमेवं विद्वान् उदयो भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयदन्तदेवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सदन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो भगवते रुद्राय शिरसे स्वाहा सम्भोधं पृथिव्यैरदाच विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमुदयो भवति नान्यः पन्था विद्येनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋषं ब्राह्मण्यजयन्तः देवाग्रे तद्ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवाः सर्वशे ईश्वरे लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् कृष्णं मनिषाण अमुं मनिषाण सर्वं मनिषाण यज्ञपदये देवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजं शक्नोऽस्मद्विवरे सञ्चतुष्पदे ॐ शान्ति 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 ॐ नमो भगवते रुद्राय उत्तरनारायणवंशधायै वषटे आशर्षिषाणो वृषभो न यद्भाधनाघन शोभनश्च विषणीनाम् सङ्कर्तनो निमिषदेकवीरशतकुं सेनादयत्साकमित्रः सङ्कर्तनेन निमिषेण धृष्टुना युक्कालेन दुष्यवनेन धृष्टुना तदिन्द्रेण जगदरन्सगर्भं युधोररिषुहस्तेन विष्णा सयुधनिन्द्रो गणेन परिधीयारथेलरक्षोहामित्रागुम् अपमाथमानः प्रपञ्चन्सेना प्रवणो युधाजयन्नस्माकमेत्य विधारथानाम् गोविदं वज्रबाहुं जयन्तमज्मप्रवृणं तमोजसा सजातावीरयत्वमिन्द्रगुं सखायोगसगुं रभत्वम् परविज्ञायस्तविरप्रवीरः सहस्वान् आजी सहमानवग्रह अभिवीरो अभिसर्वा सहोजा चैत्रमिन्द्ररथमादिष्टगोविद अभिगोत्राणि सहसागाहमानो दायो वीरश्चतमन्युरिन्द्रः यवनप्रतनाषाढयुद्धोऽस्माकं सेना
आसाम् नेता बृहस्पतिर्दक्षिणा यज्ञः पुरकेतु सोमः देवसेनानामपि पञ्चतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रे वरुणस्य राज्ञ आदित्यानाम् मरुतागम् शब्दमुग्रम् महामनसाम् भुवनस्य वानाम् घोषो देवानाम् जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकञ्जाश्वरः सागयन्तो अस्माकम् वीरामुत्तरे भवन्त्वस्मानुदेवा अवतारेषु सत्त्वनाम् महागानाम् महापुंसे उद्भ्रत्रान् वाजिनाम् युद्धदानाम् जयतामेतु घोषः उपप्रेतजयतानरस्थिरावः सन्तु बाहवः इन्द्रो शर्म यच्छत्वरादृश्याय भासत आवसृष्टा बलावतसलम्ये ब्रह्मसंसिता कच्चामित्रान् प्रविशमैषाम् कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्ताराजामृतेनाभिवस्ता गुरोर्वरीयो वरिवस्ते जयन्तम् त्वामनुवदन्तु देवाः यत्र बाणाः संवदन्ति कुमाराभिषिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतो असुरान जयन्तम् प्रतिरतम् विजयो प्रत्येव तेन यजमानो भ्रातृव्यान् जयत्यतो अनभिजितमेवाभिजयति दशकम् भवति दशाक्षरा विराट्भिराजेवो लोको विदृतावनयो लोकयो विदृत्या अतो दशाक्षरा विराडग्नम् विराट्भिराजेवान्नाद्येन प्रतिष्ठत्यस्य अन्तरिक्षमन्तरिक्षविमानी ध्रमाली नमो भगवते रुद्राय आशिषिषाणो प्रतिरथम् कवचाय प्रतिपूरुषमेककपालान् निर्वमत्येकमतिरिक्तय्यावन्तो गृह्यास्मस्तेभ्यः कमकरम् पशूनागम् शर्मासि शर्म यजमानस्य शर्म मे यच्छैव एव रुद्रो न द्वितीयाय तस्त आकृस्ते रुद्रपशुस्तञ्जुषस्वैषते रुद्रभागः सहस्वस्राम्बिकया तञ्जुषस्ववेषजङ्गवेश्वाय पुरुषाय भेषजमतो अस्मभ्यम् भेषजगुम् सुभेषजञ्यथासति सुगम्येषाय मेष्याम्बरुद्रपति मध्यपदेवम् त्रयम् श्रेयसक्करद्यतानो मत्स्य सक्करद्यतानः पशुमतः करद्यतानो व्यवसाययामहे सुगन्ध्यम् पुष्टिवर्धनम् वन्दनान् मृत्योर्मुक्षीयमामृतात् एषते रुद्रभागस्तञ्जुषस्वदेनावसेन परो मोजमतो येभ्यवदधन्वापिनागहस्तकृत्तिवासाः पुरुषमेककपालान् निर्भवति जाता एव प्रजा रुद्रा निरवदयते दृश्यमाना एव प्रजा रुद्रा निरवदयते एककमाला भवन्ति एकदैव रुद्रा निरवदयते आधिकारयति अधिकारये रुद्रम् कर्यात् मुखेन यन्ति अध्यरुद्रस्य भागधेयम् रुद्रस्य दिके भाजामेव दिशि रुद्रम् निरवदयते रुद्रावा अपशुकाया आहृत्यैनातिष्ठता दृश्याद्यमेव घ्रेष्टे अस्मै पशुर्निर्दिशति यदि न दृश्यात् ब्राह्म्यान् पशून् हिनस्ति अरण्यान् नाम अग्निवत्येव जुहोति जनेन वर्णेन जुहोति रुद्रभागः सहस्रस्राम्बिकयेत्याः एव ग्राम्या पशवः भेषजम् करोति रुद्रमतिमहीत्याः
जनयते ससंकरोति आदिदेवतते रुद्रभागनित्यागनिर्वत्यै प्रतीक्षमायन्ति रुद्रस्यान्तर्हित्यै स्वालोकाक्षवन्ते त्रयम्बकैश्चरन्ति आदित्यं च रुद्रलेन्द्रनिर्मपति यं वा अदितिः अस्यामेव प्रतिष्ठन्ति विभ्राट् बृहत्रिपतु सौम्यं मध्वायुर्धरज्ञपतावविह्रतं राजजूतो यो अभिरक्षति प्रजापुरोषपुरुषा विराजते ॐ नमो भगवते रुद्राय प्रतिवर्षं बिभ्राजते भौषजे रुद्रासुरो महादिवस्कं शर्धो मारुतं वृक्ष ईशवे ैररुणेयस्त्वं पुरुषा विगतं पाशिरुत्मना राजानमध्वरस्य रुद्रगुं होतारगुं सत्यजगुं रोदस्योरचित्तान्निरण्यरूपमवसे कृतत्वम् अग्निर्होता निधसादाय जीयादमस्ते मातुस्वरमावलोके दत्ता कृष्णीनामुतमध्ययुक्तः भीमकर्देववीन्द्रो अद्य यज्ञस्य जिह्वामभिधामदुह्यासुरभिर्वसानो भद्रामकर्देववीन्द्रो अद्य अग्रकरग्निस्तनयन् निबध्यौ क्षामारेरिहद्वीरुधः समञ्जन् यो यज्ञानो विहिमित्रो अद्यकारोदसी भानुनाभाग्यन्तः देवसोनिपुर्वणि कहोतर्घोषावस्तोरेरिरे यज्ञियासः यस्मिन् सकुं सौभगानि तरिवे पावके स्तमविश्वासुक्षितयः पृथक् अस्यामतं काममग्ने तभोत्यस्यामरयुं रयिवः सुवीरम् सश्मितानस्तन्यतो रोचनस्था अजरेभिर्नागदभिर्यविष्टः आयुष्ये विश्वतो ददभयमग्निर्वरेण्यः आयोता अग्ने हविषो जुषाणो घृतप्रजीतो घृतयो निरेधीर्णं पीत्वा मधुजागृगव्यं पितेव पुत्रमभिरक्षतादिवं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे जनाभिसुष्ठुतिं दिवस्परि प्रथमं यज्ञे अग्निरस्मद्वितीयं पावनवन्योग्ने बृहद्विरोचसे विधानो रुक्म और्व्याभ्यध्यौ घुर्मर्षमायुश्रिये रुचानः आयुधिषे कृपतिं तेज आनक्षुचिरे कालिषिक्तं जौरभीके मनसातोद उदशिक्षस्व भव्यस्य शिक्षो सहन्तमाभरद्युम्नस्य दासः रयुं विश्वायश्च ऋषणीरभ्यासाभारेतनासहगुं रयुगुं सहस्व आभराजस्य गोमतः उद्धान्नाय वशान्नाय सोमवृषाय वेधसे अस्य सत्त्वा चक्रे अग्ने जन्धाराजेव वृकेक्षेष्यन्तः आयोगं जिमवस आसवोद्यमिषं चलः अस्मे वर्चस्ववीर्यं कोशकुं हरिमणि अग्ने पावकरोचिषा मन्द्रया देव निर्मया रक्षिरक्षिरा पावकदी दिवाग्ने देवागुं इहावः
Dear devotees, we are ready to Sashtang Namaskar. So stretch yourself. You have limited space to stand. So you don't have space to Sashtang Namaskar. Just do Manasa Sashtang Namaskar. If you want to stand up, you can stand up. If you don't want to stand up, you can sit and do Manasa Sashtang Namaskar. Thank you. Agum Seshu Disat Vasurantariksha Sarthota Vedishat Adhikarodana Nasade Viratma Sarva Satyo Vasaramya Rajar Jaja Atrija Ratam Pravate Radaki Vetma Savate Virjaya Virvana Bhimakta Jarage Rikha Yasya Trisha Vikramanesho Bhavanani Vishwa Vrambakaya Ramahe Sukandhim Vashtevardhanam Urvarakati Bhavandanam Mrtyormukshe Yamamrataare Pranemahe Mayan Devasya Bhojanam Shretakam Sarvadatamam Brahmanasya Dhimahe Krishnayanim Kalpayata Prasarupani Vimshata Adhinjata Prajapatihe Adagarbham Dadakute Tadakhe Bhodasya Jatappatireka Asit Sadhākārapatire Jāmudevāṁ Kasmai Devāya Havisha Videma Umāmaheshwarābhyāṁ Namaha Yapranata Nimisato Mahitvari Kaitra Jājagato Bhabhuva Yagīše Asyat Vipadascha Dushpadak Kasmai Devāya Havisha Videma Umāmaheshwarābhyāṁ Namaha Brahmajñānam Paramam Purastāt Vidhi Madasarajo Vena Avaha Sabhatiya Upama Asya Vittha Sarasya Yodimasatasya Vivaha Vittya Umāmaheshwarābhyāṁ Namaha Mahidhyā Prithivíjana Imai Yajñam Nivikshata Vipratān Hari Bhavihi Manasa Umāmaheshwarābhyāṁ Namaha
वचसा उमामहेश्वराभ्यां नमः अग्नेय सुभदाराये अस्मानि विश्वानि देवमयुनानि विद्वान् योऽध्यमज्जुराणमे न भूयिष्ठां ते नम भुक्तिं विदेम अभ्याम् उमामहेश्वराभ्यां नमः नाते अग्ने रुद्रिया तनोस्तयानः पाहि तस्यास्ते स्वाहा जाते अग्नेयाशया रजाशया हराशया तनोर्वशिखा रह्वरेष्ठा द्रुम्वचो अपावधि प्रेणं वचो अपावधि स्वाहा अभ्याम् उमामहेश्वराभ्यां नमः इमयमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्मा मन्त्राणार्कविषस्तावहन्त्रे नाराजन हरिणामादयस्व उमामहेश्वराभ्यां नमः हर हर महादेव भूताय च नमः हरिताय च नमः नमो विष्णवे च नमः